गुरुगीता प्रथमो अध्यायः। अचिन्त्या व्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ऋषिरऊचुः श्रुतश्रुतमहाप्राज्ञा निगमागमपारगा गुरुस्वरूपमस्माकं ब्रूहि सर्वमलापहं। यस्य श्रवणमात्रेण देहि दुःखाद्विमुच्यते येन मार्गेण मुनयः सर्वज्ञत्वं प्रपेदिरे। यत् प्राप्य न पुनर्यान्ति नरः संसारबन्धनं तथा विधि परं तत्त्वा व्यक्तव्यमधुना त्वया। गुह्यतमं सारं गुरुगीता विशेषतः तत्प्रसादाच्च श्रोतव्या तत्सर्वं ब्रूहि सूतनः। इति सम्प्रार्थितः सूतो मुनिसङ्घैर्मुहुर्मुहुः। कुतूहलेन ममता प्रोवाच मधुरं वचः। सूत उवाच शृणुध्वं मुनयः सर्वे श्रद्धया परया मुदा। वदामि भवरोगघ्ने गीतामातृस्वरूपिणी। पुरा कैलासशिखरे सिद्धगन्धर्वसेविते तत्र कल्पलता पुष्प मन्दिरेऽत्यन्तसुन्दरे। व्याघ्राजिने समासेनं शुकादिमुनिवन्दितं बोधयन्तं परं तत्त्वा मध्ये मुनिगणं क्वचित् प्रणम्य नमस्कुर्वन्तमादरान्। दृष्ट्वा विस्मयमापन्ना पार्वती परिपृच्छते। पार्वत्युवाच नमो देवदेवेश परात्पर जगद्गुरो। त्वां नमस्कुर्वते भक्त्या सुरासुरनराः सदा। विधि विष्णुमहेन्द्राद्यैर्वन्द्यः खलु सदा भवान्। नमस्करोऽसि कस्मै त्वां नमस्काराश्रयः किल। दृष्ट्वैतत्कर्म विपुला माश्रश्च प्रतिभाति मे। किमेतन्नः विजानेऽहं कृपया वद मे प्रभो। भगवन् सर्वधर्मज्ञ व्रतानां व्रतनायकं ब्रूहि मे कृपया शम्भो गुरो माहात्म्यमुत्तमं। केन मार्गेण भो स्वामिन् देहि ब्रह्ममयो भवेत् तत्कृपा कुरु मे स्वामिन् नमामि चरणौ तव। इति सम्प्रार्थितः सस्वन् महादेवो महेश्वरः। आनन्दभरितः स्वान्ते पार्वतीमिदमब्रवीत्। श्रीमहादेव उवाच न वक्तव्यमिदं देवे रहस्यातिरहस्यकं। न कस्यापि पुरा प्रोक्ता तद्वभर्त्यर्थवा। वदामि तद् मम रूपासि देवि त्वा
तत्कथयामि ते लोकोपकारकः प्रश्नो न केनापि कृतः पुरा यस्य देवे परा भक्तिर्यथा देव तथा गुरो तस्यैते कथिता ह्यर्थाः प्रकाशन्ते महात्मनः यो गुरो स शिवः प्रोक्ता यः शिवः स गुरो स्मृतः विकल्पं यस्तु कुर्वीत स नरो गुरुतल्पगः दुर्लभं त्रिषु लोकेषु तच्छृणुष्वं वदाम्यहम् गुरुब्रह्म विना न्यायः सत्यं सत्यं वरानने वेदशास्त्रपुराणानि चेतिहासादिकानि च मन्त्रयन्त्रादिविद्यानां मोहनोच्चाटनादिकं शैवशाला शाक्तागमादीनि अन्ये च बहवो मता अप्रभंसा समस्तानां जीवानां भ्रान्तचेतसां जपस्तपो व्रतं तीर्थं यज्ञो दानं तथैव च गुरुतत्त्वमविज्ञाय सर्वं व्यर्थं बभेत् प्रिये गुरुबुद्ध्यात्ममनो न्यायात् सत्यं सत्यं वरानने तल्लाभार्था प्रयत्नस्तु कर्तव्यश्च मनीषिभिः गूढा विद्या जगन्माया देहश्चाज्ञानसम्भवः विज्ञानं यत् प्रसादेन गुरुशब्देन कथ्यते तद्घृणिकमलतद्वं दद्वन्तापनिवारकं तारकं भवसिन्धोश्च तं गुरु प्रणमाम्यहं देहि ब्रह्म भवेदस्मात् तत्कृतार्थं वदामि तत् सर्वपापविशुद्धात्मा श्री गुरोः पादसेवनः सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः गुरुपादोदकं पीत्वा शेषं शिरसि धारयन् शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसा गुरोः पादोदकं यस्मत् संसारार्णवतारणतारकं ज्ञानमूलहरणं जन्मकर्मनिवारकं ज्ञानविज्ञानसिद्ध्यर्थं गुरुपादोदकं पिबेत् गुरुपादोदकं पानं गुरोरुच्चिष्टभोजनं गुरोर्मूर्तेः सदा ध्यानं गुरोर्नाम्नः सदा जपः स्वदेशिकस्यैव वचनामकीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं स्वदेशिकस्यै वचनामचिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं यदपादरेणुर्वै नित्यं कोऽपि संसारवाधिसौ सेतुबन्धाय तेनाथं देशिकं तमुपास्महे यदनुग्रहमहामन्त्रेण शोकमोहौ विनश्यतः तस्मै श्रीदेशिकेन्द्राय नमोऽस्तु परमात्मने यस्मादनुग्रहं लब्ध्वा मदज्ञानमुत्सृजेत् तस्मै श्रीदेशिकेन्द्राय
नमश्चाभीष्टसिद्धये काशीक्षेत्रे निवासश्च जाह्नवी चरणोदकम् गुरो विश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चयः गुरुसेवा गया प्रोक्ता देहस्यादक्षयो वटः तत्पादं विष्णुपादं स्यात् तत्र दन्तमनन्तकम् गुरोर्मूर्ति स्मरेत् नित्यं गुरोर्नाम सदा जपेत् गुरोराज्ञा प्रकुर्वीत गुरोरन्यं न भावयेत् गुरो वक्त्रे स्थितं ब्रह्म प्राप्यते तत्प्रसादतः गुरोर्ध्यानं सदा कुर्यात् कुलस्त्रीष्वपतिं यथा स्वाश्रमं च स्वजातिं च स्वाकीर्तिं पुष्टिवर्धनं तत्सर्वं परित्यज्य गुरुमेव समाश्रयेत् अनन्याश्चिन्तयन्तो मे सुलभः परमं सुखम् तस्मात् सर्वप्रयत्नेन गुरोराराधनं कुरु गुरो वक्त्रेण स्थिता विद्या गुरो भक्त्या च लभ्यते त्रैलोक्ये स्फुटितवक्तारो देवर्षि पितृमानवाः गुरुकाराश्चान्धकारो हि ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्म गुरोरेव न संशयः गुकारो भवरोगः स्यात् ऋकारस्तन्निरोधकृत् गुकारो चान्धकारस्तु भवरोगत्याश्च गुरुरित्यभिधीयते अन्धकाराः विनाशित्वात् गुरुरित्यभिधीयते गुकारश्च गुणातीतो रूपातीतो ऋकारकः गुणरूपविहीनत्वात् गुरुरित्यभिधीयते गुकारः प्रथमो वर्णो माया द्विगुणभाषकः ऋकारोऽस्मीति परं ब्रह्म माया भ्रान्ति विमोचनम् एवं गुरुपदं श्रेष्ठ देवानामपि दुर्लभम्